श्रीचक्राङ्कितविश्वदिव्यनगरी सिंहासनाध्यासिनीम् अङ्के लालितरामकृष्णचरितां बौद्धैर्जनैर्मण्डिताम् आचार्यप्रवरैश्च नानकदयानन्दादिभिर्नन्दितां वन्दे भारतमातरं सुरवरां वात्सल्यपूर्णां धरां प्रालेयाद्रियसुधाधवलितो दीचिदिशाभूषितां गङ्गा हैन्दवसिन्धुवार्तिलहरी गुञ्जद्गुणासात्रयीं माङ्गल्यां मलयाचलानिलचलत् माध्वीसुमालङ्कृतां वन्दे भारतमातरं सुरवरां वात्सल्यपूर्णां धराम्। उर्वीहीरकतारहारतरलां सर्वारिपर्वामलां सस्यश्यामलसुन्दरां फलभरां सर्वार्धसंसाधिकां सत्यज्ञानपराक्रमैकनिलयां स्वर्गापवर्गास्पदां वन्दे भारतमातरं सुरवरां वात्सल्यपूर्णां धरां। त्वां दुर्गां दशसहस्रधारणकरां त्वामेव लक्ष्मीं वरां ब्राह्मीं त्वां निगमागमाञ्चितपथ प्रस्थानविस्तारितां 30 कोटिसुरेश्वरैकपदवी तीर्थालयालङ्कृतां वन्दे भारतमातरं सुरवरां वात्सल्यपूर्णां धरां। ज्योत्स्ना शुभ्रवितानदीप्तविपिने दिव्येत्पुरे कन्धरे कृत्स्नामोदसुगन्धबन्धुरतनु राजत्प्रजारञ्जितां हिन्दूजीवनतत्त्वभावनकला साहित्यसम्पद्युतां वन्दे भारतमातरं सुरवरां वात्सल्यपूर्णां धरां। द्वारे श्रीहरिपादवारिमुखरे धौतालयाधिष्ठितां कन्यापादशिलाविलोललहरी गायद्विवेकोदयां काषायाम्बरचुम्बिताम्बरयसः कादम्बरीकेतनां वन्दे भारतमातरं सुरवरां वात्सल्यपूर्णां धरां। श्रीमद्विश्वगुरुत्वसत्त्वपदवी विभ्राजितां विश्रुतां आर्यं कर्तुमशेषविश्वमनिशं कार्यं करे कल्पितां सर्वोर्वी शरणागतार्तिहरणां सर्वारिगर्वापहां वन्दे भारतमातरं सुरवरां वात्सल्यपूर्णां धरां। विश्वाजेयबलौघसाधनरतां सौशील्यसम्पूजितां श्रेयोदायकमोक्षसाधकफले वीरव्रते संस्थितां। स्वेन स्वीकृतकार्यसाधकमतिं सद्धर्महृद्दीपितां वन्दे भारतमातरं सुरवरां वात्सल्यपूर्णां धराम्। अष्टकं भारती धात्र्याः नित्यं भक्त्या पठन्ति ये सद्धर्माचरणे तेषां बुद्धिसिद्धिश्च जायते। भारत माता की जय।